ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोदशे पाठे तत्र सर्वादौ तावत् वयं मार्गसंस्कारगत्योः इति धातुं पठितवन्तः। तदनन्तरं शुल्क अतिस्पर्शने इति धातुं पठितवन्तः। तदनन्तरं चपि गत्यां क्षपि क्षान्त्यां क्षजि कृच्छ्रजीवने श्वर्तगत्यां श्वभ्र इत्यपि गत्यां ज्ञप इति धातुञ्च तत्र ज्ञाने ज्ञापनार्थे च वयं पठितवन्तः। अत्र धातुपाठे एव ज्ञपमिच्च इति उक्तम्। अतः मितां ह्रस्वः इत्यनेन प्रकृते ह्रस्वो भवति। नाम उपतः वृद्ध्या यः आकारः लब्धः भवति तस्य आकारस्य अकारविधानं भवति। तदनन्तरं यमचपरिवेषणे, नाम अयमपि मित् भवति, परिवेषणार्थकः धातुः। अपि च परिवेषणम् इह वेष्टनं भवति, न तु भोजना नापि वेष्टना इति। यमयति चन्द्रं परिवेष्टते इत्यर्थः इति तत्र अर्थः अस्माभिः दृष्टः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। आम्, तत्र कश्चन विचारः परिवेष्टते इत्यर्थ इति। अनेन इह परिविशेषणेन्ताल्युटि परिवेषणशब्दः इति सूचितं। न च वेष्टने अपि अर्थे यमेः अमन्तत्वादेव सिद्धे मित्त्वविधिर्व्यर्थिति वाच्यम्। एवं खलु, यमेः अमन्तत्वात् मित्त्वं भवति। तदस्माभिः भुवादिगणे पठितं, भवन्तः स्मरेयुः। तत्र एकं गणसूत्रम् अस्माभिः पठितमासीत्। किं? जनीजुरुषक्सनुरञ्जो मन्ताश्च इति। एवं खलु? कुतः कथयति? न कम्यमिचमाम् इति निषेधोऽपि तत्रैव पठितः आसीत् इति। मित्त्वप्रतिषेधप्रकरणस्थे यमोपरिवेषणे इत्यपि तत्रैव इति। घटाद्यन्तरगणसूत्रे अपरिवेषणे इति पर्युदासेन भोजनतः अन्यत्र वेष्टने अर्थे मित्त्वनिषेधस्य प्राप्तौ मित्त्वप्रापणार्थत्वात् यमो अपरिवेषणे इत्यत्र परिवेषणशब्देन भोजनायाः एव विवक्षितत्वेन वेष्टने यमेः मित्त्वनिषेधस्य प्रसङ्गात्। अत एव यमिर्भोजनातः अन्यत्र नमिदिति व्याख्यातं मूलकृता। भोजनायां तु यमः अपरिवेषणे इति मित्त्वनिषेधविधौ भोजनायाः पर्युदासादेव तत्र मित्त्वनिषेधात् अमन्तत्वादेव मित्त्वप्राप्तेः, नाम तदेव गणसूत्रेण मित्त्वं यत् प्राप्तं भवति। चुरादौ परिवेषणशब्देन वेष्टनमेव विवक्षितं, न तु भोजना इत्यास्तां तावत् इति सैद्धान्तिकः विषयः कश्चन एतद्धातुसन्दर्भे अस्माभिः गते पाठे पठितः। अस्य धातोः रूपाणि तु अस्माभिः वक्तव्यानि सन्ति। एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे तत्र चुरादिप्रकरणस्य त्रयोदशः पाठः सम्पन्नः अभूत्। अधुना तावत् प्रकरणस्यास्य पञ्चदशः पाठः अस्माकं क्रमे, क्षन्तव्यः, चतुर्दशः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र
अस्य यम यमि इति ण्यन्तस्य वयं रूपाणि वदामः। तत्र लटिपरस्मैपदपक्षे यमयति यमयतः यमयन्ति यमयसि यमयथः यमयथ यमयामि यमयावः यमयामः। आत्मनेपदपक्षे यमयते यमयेते यमयन्ते यमयसे यमयेथे यमयध्वे यमये यमयावहे यमयामहे। लिटि परस्मैपदपक्षे यमयाञ्चकार यमयाञ्चक्रतुः यमयाञ्चक्रुः यमयाञ्चकर्थ यमयाञ्चक्रतुः यमयाञ्चक्र यमयाञ्चकार यमयाञ्चकर यमयाञ्चक्रुव यमयाञ्चक्रुम। भुवः अनुप्रयोगे यमयां बभूव यमयां बभूवतुः यमयां बभूवुः यमयां बभूविथ यमयां बभूवथुः यमयां बभूव यमयां बभूव यमयां बभूविव यमयां बभूविम। असः अनुप्रयोगे यमयामास यमयामासतुः यमयामासुः यमयामासिथ यमयामासथुः यमयामास यमयामास यमयामासिव यमयामासिम। लुटः अनुप्रयोग नैव। आत्मनेपदपक्षे यमयाञ्चक्रे यमयाञ्चक्राते यमयाञ्चक्रिरे यमयाञ्चकृषे यमयाञ्चक्राथे यमयाञ्चकृड्भे यमयाञ्चक्रे यमयाञ्चकृवहे यमयाञ्चकृमहे। लिटि परस्मैपदपक्षे यमयिता यमयितारौ यमयितारः यमयितासि यमयितास्थः यमयितास्थ यमयितास्मि यमयितास्वः यमयितास्मः। आत्मनेपदपक्षे यमयिता यमयितारौ यमयितारः यमयितासे यमयितासाथे यमयिताध्वे यमयिताहे यमयितास्वहे यमयितास्महे। लृटि परस्मैपदपक्षे यमयिता यमयितारौ यमयितारः क्षन्तव्यः यमयिष्यति यमयिष्यतः यमयिष्यन्ति यमयिष्यसि यमयिष्यर्थः यमयिष्यथ यमयिष्यामि यमयिष्यावः यमयिष्यामः। आत्मनेपदपक्षे यमयिष्यते यमयिष्येते यमयिष्यन्ते यमयिष्यसे यमयिष्येथे यमयिष्यध्वे यमयिष्ये यमयिष्यावहे यमयिष्यामहे। लोटि परस्मैपदपक्षे यमयतु यमयतात् यमयतां यमयन्तु यमय यमयतात् यमयतं यमयत यमयानि यमयाव यमयाम। आत्मनेपदपक्षे यमयतां यमयेतां यमयन्तां यमयस्व यमयेथां यमयध्वं यमयै यमयावहै यमयामहै। लङि परस्मैपदपक्षे अयमयत् अयमयताम् अयमन् अयमयन् अयमयः अयमयतम् अयमयत अयमयत् अयमयम् अयमयाव अयमयाम। ततः आत्मनेपदपक्षे अयमयत अयमयेताम् अयमयन्त अयमयथाः अयमयेथाम् अयमयध्वम् अयमये अयमयावहि अयमयामहि। विधिलिङ्गि परस्मैपदपक्षे यमयेत् यमयेत् यमयेतां यमयेयुः यमयेः यमयेतं यमयेत यमयेयं यमयेव यमयेम। आत्मनेपदपक्षे यमयेत यमयेयातां यमयेरन् यमयेथाः यमयेयाथां यमयेध्वं यमयेय यमयेवहि यमयेमहि। आशीलिङ्गि परस्मैपदपक्षे यम्यात् यम्यास्तां यम्यासुः यम्याः यम्यास्तं यम्यास्त यम्यासं यम्यास्व यम्यास्म। आत्मनेपदपक्षे यमयिषीष्ट यमयिषीयास्तां यमयिषीरन् यमयिषीष्ठाः यमयिषीयास्थां यमयिषीढ्वं यमयिषीय यमयिषीवहि यमयिषीमहि। ततः लुङि परस्मैपदपक्षे अयीयमत् अयीयमताम् अयीयमन् अयीयमः अयीयमतम् अयीयमत अयीयमम् अयीयमाव अयीयमाम। आत्मनेपदपक्षे अयीयमत अयीयमेताम् अयीयमन्त अयीयमथाः अयीयमेथाम् अयीयमध्वम् अयीयमे अयीयमावहि अयीयमामहि। आशीलिङ्गि परस्मैपदपक्षे अयमयिष्यत् अयमयिष्यताम् अयमयिष्यन् अयमयिष्यः अयमयिष्यत्तम् अयमयिष्यत अयमयिष्यम् अयमयिष्याव अयमयिष्याम। आत्मनेपदपक्षे अयमयिष्यत अयमयिष्येताम् अयमयिष्यन्त अयमयिष्यथाः अयमयिष्येथाम् अयमयिष्यध्वम् अयमयिष्ये अयमयिष्यावहि अयमयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे अग्रिमः धातुः अस्ति चः परिकल्पने। परिकल्पने इति अन्यः पाठः अपि अत्र दृश्यते। शाठ्यं
अथवा दम्भित्वम् एतादृशे अर्थे अयं धातुः भवति। एवं खलु। व्याख्याता कथयति इत आरभ्य चियचयने इत्येतत् पर्यन्तं चेत्यनुवर्तते अतस्तेषां मित्वात् णिचि ह्रस्वः इति। एवं खलु इति अत्र स्मर्तव्यं। चियचयने एतावत् पर्यन्तं च इत्यस्य अनुवर्तनं वर्तते। च इति अनुवर्तनसामर्थ्यात् मित्वम् इत्यस्य अनुवर्तनमपि अत्र अस्ति इति भावः। यथा ञपधातोः सन्दर्भे नाम यम इत्यत्र च अस्माभिः यथा चकारस्य अनुवर्तनेन एवमेव किल किं पठितं तत्र चान्मित् यम च परिवेषणे एवं सः चकारः चिय इति धातुं यावत् अनुवर्तते अतः कृत्वा मित्वं भवति एतेषां धातूनाम् अतः मितां ह्रस्वः इति तत्र अवगन्तव्यम्। तदेव व्याख्यात्रा उक्तम् अतस्तेषां मित्वात् णिचि ह्रस्वः तदाह चहयति कथयति नन्वनेनैव सिद्धे अग्रे चुराद्यन्तरगणे कथादौ अस्य पाठः व्यर्थः इत्यतः कथादौ इति मूले उक्तं खलु। कथादौ वक्ष्यमाणस्य तु अदन्तत्वेन अग्लोपित्वात् दीर्घसंवदभावौ न अचचहत् कथयति पश्यन्तु व्याख्याता कथादयः अदन्ताः इति वक्ष्यन्ते तस्मान्निचि अल्लोपे चहयति इत्यादौ अल्लोपस्य स्थानिवत्वात् वृद्ध्यभावे मित्वात् ह्रस्वे च न विशेषः तथापि अदन्तात् चङिणौ अल्लोपे सति अग्लोपितया सन्वत्वदीर्घयोः अभावे अचचहत् इति रूपम् अस्ति फलमित्यर्थः। एतद् रूपम् अत्र फलम् अस्ति इति भावः। नाग्लोपिशास्त्रुताम् इति व्यवस्था च अग्रे अस्माभिः अचिरेण पठिष्यते। तत्र कथादौ अस्य पाठस्य प्रयोजनं किञ्चित् अत्र उक्तं किञ्चित् अग्रेपि स्फुटीभविष्यति भवतु। अस्य रूपाणि कथयामः। नाम अचचहत् इति कथादौ पाठसामर्थ्यात् रूपं भवति अत्र तु अचीचहत् इत्येव भविष्यति इति भावः। अतः मूले अचीचहत् इत्युक्तं खलु। एवं किल। अतः अस्य लटि परस्मैपदपक्षे रूपाणि कथयामः। चहयति चहयतः चहयन्ति चहयसि चहयथः चहयथ चहयामि चहयावः चहयामः आत्मनेपदपक्षे चहयते चहयेते चहयन्ते चहयसे चहयेथे चहयध्वे चहये चहयावहे चहयामहे। लिटि परस्मैपदपक्षे चहयाञ्चकार चहयाञ्चक्रतुः चहयाञ्चक्रुः चहयाञ्चकर्थ चहयाञ्चक्रतुः चहयाञ्चक्र चहयाञ्चकार चहयाञ्चकर चहयाञ्चक्रुव चहयाञ्चक्रुम। ततः भुवः अनुप्रयोगे चहयां बभूव चहयां बभूवतुः चहयां बभूवुः चहयां बभूविथ चहयां बभूवथुः चहयां बभूव चहयां बभूव चहयां बभूविव चहयां बभूविम। असः अनुप्रयोगे चहयामास चहयामासतुः चहयामासुः चहयामासिथ चहयामासथुः चहयामास चहयामास चहयामासिव चहयामासिम। आत्मनेपदपक्षे चहयाञ्चक्रे चहयाञ्चक्राते चहयाञ्चक्रिरे चहयाञ्चक्रुषे चहयाञ्चक्रातेः चहयाञ्चक्रुढ्वे चहयाञ्चक्रे चहयाञ्चक्रुवहे चहयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे चहयिता चहयितारौ चहयितारः चहयितासि चहयितास्थः चहयितास्थ चहयितास्मि चहयितास्वः चहयितास्मः। आत्मनेपदपक्षे चहयिता चहयितारौ चहयितारः चहयितासे चहयितासाथे चहयिताध्वे चहयिताहे चहयितास्वहे चहयितास्महे। लृटि परस्मैपदपक्षे चहयिष्यति चहयिष्यतः चहयिष्यन्ति चहयिष्यसि चहयिष्यथः चहयिष्यथ चहयिष्यामि चहयिष्यावः चहयिष्यामः। आत्मनेपदपक्षे चहयिष्यते चहयिष्येते चहयिष्यन्ते
चहयिष्यसे, चहयिष्येथे, चहयिष्यध्वे, चहयिष्ये, चहयिष्यावहे, चहयिष्यामहे। लोटि परस्मैपदपक्षे चहयतु, चहयतात्, चहयतां, चहयन्तु। चहय, चहयतात्, चहयतं, चहयत, चहयानि, चहयाव, चहयाम। प्रथमपुरुषस्य द्विवचने चहयताम् इति अस्तु। आत्मनेपदपक्षे चहयतां, चहयेतां, चहयन्तां, चहयस्व, चहयेथां, चहयुध्वं, चहयै, चहयावहै, चहयामहै। लङि परस्मैपदपक्षे अचहयत्, अचहयताम्, अचहयन्, अचहयः, अचहयतम्, अचहयत, अचहयम्, अचहयाव, अचहयाम। आत्मनेपदपक्षे अचहयत, अचहयेताम्, अचहयन्त, अचहयथाः, अचहयेथाम्, अचहयध्वम्, अचहये, अचहयावहि, अचहयामहि। विधिलिङ्गि परस्मैपदपक्षे चहयेत्, चहयेतां, चहयेयुः, चहयेः, चहयेतं, चहयेत, चहयेयं, चहयेव, चहयेम। आत्मनेपदपक्षे चहयेत, चहयेयातां, चहयेरन्, चहयेथाः, चहयेयाथां, चहयेध्वं, चहयेय, चहयेवहि, चहयेमहि। आशीलिङ्गि परस्मैपदपक्षे चह्यात्, चह्यास्तां, चह्यासुः, चह्याः, चह्यास्तं, चह्यास्त, चह्यासं, चह्यास्व, चह्यास्म। ततः आत्मनेपदपक्षे आशीलिङ्गि चहयिषीष्ट, चहयिषीयास्तां, चहयिषीरन्, चहयिषीष्ठाः, चहयिषीयास्थां, चहयिषीध्वं, चहयिषीय, चहयिषीवहि, चहयिषीमहि। ततः लुङि परस्मैपदपक्षे अचीचहत्, अचीचहताम्, अचीचहन्, अचीचहः, अचीचहतम्, अचीचहत, अचीचहम्, अचीचहाव, अचीचहाम। आत्मनेपदपक्षे अचीचहत, अचीचहेताम्, अचीचहन्त, अचीचहथाः, अचीचहेथाम्, अचीचहध्वम्, अचीचहे, अचीचहावहि, अचीचहामहि। लृङि परस्मैपदपक्षे अचहिष्यत्, अचहिष्यताम्, अचहिष्यन्, अचहिष्यः, अचहिष्यतम्, अचहिष्यत, अचहिष्यम्, अचहिष्याव, अचहिष्याम। आत्मनेपदपक्षे अचहिष्यत, अचहयिष्यत, अचहयिष्येताम्, अचहयिष्यन्त, अचहयिष्यथाः, अचहयिष्येथाम्, अचहयिष्यध्वम्, अचहयिष्ये, अचहयिष्यावहि, अचहयिष्यामहि। इति इमानि रूपाणि चहधातोः भवन्ति। अत्र पाठभेदः अस्ति। चप इत्येके चपयति इति कथयति, व्याख्याता कथयति चप इत्येके इति। चः परिकल्पने इत्यस्य स्थाने चप इत्येके पठन्ति इत्यर्थः। अस्तु, अस्य रूपाणि कथयामः। चपयति, चपयतः। अत्रापि च इत्यस्य अनुवर्तनात् मित्वसम्बन्धः अस्ति एव, मितां ह्रस्वः इति अत्रापि अनुवर्तते इति भावः। अस्तु, तर्हि लटि परस्मैपदपक्षे चपयति, चपयतः, चपयन्ति, चपयसि, चपयथः, चपयथ, चपयामि, चपयावः, चपयामः। आत्मनेपदपक्षे चपयते, चपयेते, चपयन्ते, चपयसे, चपयेथे, चपयध्वे, चपये, चपयावहे, चपयामहे। ततः लिटि परस्मैपदपक्षे चपयाञ्चकार, चपयाञ्चक्रतुः, चपयाञ्चक्रुः, चपयाञ्चकर्थ, चपयाञ्चकृथुः, चपयाञ्चक्र, चपयाञ्चकार, चपयाञ्चकर, चपयाञ्चक्रुव, चपयाञ्चकृम। भुवः अनुप्रयोगे चपयां बभूव, चपयां बभूवतुः, चपयां बभूवुः, चपयां बभूविथ, चपयां बभूवथुः, चपयां बभूव, चपयां बभूव, चपयां बभूविव, चपयां बभूविम। ततः असः अनुप्रयोगे चपयामास, चपयामासतुः, चपयामासुः, चपयामासिथ, चपयामासतुः, चपयामास, चपयामास, चपयामासिव, चपयामासिम। आत्मनेपदपक्षे चपयाञ्चक्रे, चपयाञ्चक्राते, चपयाञ्चक्रिरे, चपयाञ्चक्रुषे, चपयाञ्चक्राथे, चपयाञ्चक्रुड्ढे, चपयाञ्चक्रे, चपयाञ्चक्रुवहे, चपयाञ्चक्रुमहे। भुवः नैव। लुटि परस्मैपदपक्षे चपयिता, चपयितारौ, चपयितारः, चपयितासि, चपयितास्थः, चपयितास्थ, चपयितास्मि, चपयितास्वः, चपयितास्मः। आत्मनेपदपक्षे चपयिता, चपयितारौ, चपयितारः, चपयितासे, चपयितासाथे, चपयिताध्वे, चपयिताहे, चपयितास्वहे, चपयितास्महे। लृटि परस्मैपदपक्षे
चपयिष्यति चपयिष्यतः चपयिष्यन्ति चपयिष्यसि चपयिष्यथः चपयिष्यथः चपयिष्यामि चपयिष्यावः चपयिष्यामः आत्मनेपदपक्षे चपयिष्यते चपयिष्येते चपयिष्यन्ते चपयिष्यसे चपयिष्येथे चपयिष्यध्वे चपयिष्ये चपयिष्यावहे चपयिष्यामहे। ततः लोटि परस्मैपदपक्षे चपयतु चपयतात् चपयतां चपयन्तु चपय चपयतात् चपयतं चपयत चपयानि चपयाव चपयाम आत्मनेपदपक्षे चपयतां चपयेतां चपयन्तां चपयस्व चपयेथां चपयध्वं चपयै चपयावहै चपयामहै। लङि परस्मैपदपक्षे तत्र अचपयत् अचपयताम् अचपयन् अचपयः अचपयतम् अचपयत अचपयम् अचपयाव अचपयाम आत्मनेपदपक्षे अचपयत अचपयेताम् अचपयन्त अचपयथाः अचपयेथाम् अचपयध्वम् अचपये अचपयावहि अचपयामहि। ततः विधिलिङ् परस्मैपदपक्षे चपयेत् चपयेत्तां चपयेयुः चपयेः चपयेतं चपयेत चपयेयं चपयेव चपयेम आत्मनेपदपक्षे चपयेत चपयेयातां चपयेरन् चपयेथाः चपयेयाथां चपयेध्वं चपयेय चपयेवहि चपयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे चप्यात् चप्यास्तां चप्यासुः चप्याः चप्यास्तं चप्यास्ता चप्यासं चप्यास्व चप्यास्म आत्मनेपदपक्षे चपयिषीष्ट चपयिषीयास्तां चपयिषीरन् चपयिषीष्ठाः चपयिषीयास्थां चपयिषीध्वं चपयिषीय चपयिषीवहि चपयिषीमहि। ततः लुङि परस्मैपदपक्षे अचीचपत् अचीचपे अचीचपताम् अचीचपन् अचीचपः अचीचपत्तम् अचीचपत अचीचपम् अचीचपाव अचीचपाम आत्मनेपदपक्षे अचीचपत अचीचपेताम् अचीचपन्त अचीचपथाः अचीचपेथाम् अचीचपध्वम् अचीचपे अचीचपावहि अचीचपामहि। ततः लृङि परस्मैपदपक्षे अचपयिष्यत् अचपयिष्यताम् अचपयिष्यन् अचपयिष्यः अचपयिष्यतम् अचपयिष्यत अचपयिष्यम् अचपयिष्याव अचपयिष्याम आत्मनेपदपक्षे अचपयिष्यत अचपयिष्येताम् अचपयिष्यन्त अचपयिष्यथाः अचपयिष्येथाम् अचपयिष्यध्वम् अचपयिष्ये अचपयिष्यावहि अचपयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते रः त्यागे इत्येके कथादेस्तु अररहत् अत्र अरीरहत् इति भविष्यति प्रायः एवं खलु एवम् अस्तु व्याख्याता कथयति रहत्यागे इत्येके इत्यपि तथैव व्याख्येयम् एवञ्च ज्ञपादिषु पञ्चसु चः धातुः चपधातुः रः धातुर्वा अन्यतमस्तृतीयः बलधातुश्चतुर्थः अग्रे पठिष्यति छिङ्धातुः पञ्चमः इति कृत्वा ज्ञपादिपञ्चानां मतत्रयेऽपि पञ्चत्वात् ज्ञपादिपञ्चकत्वस्य न विरोधः। रहत्यागे इत्यस्यापि कथादिपाठफलमाह कथादेस्तु अररहत् इति अदन्तत्वेन अग्लोपित्वान्न दीर्घः सन्वत्वे इति भावः। अस्तु रूपाणि वदामः। रः इत्यस्य राहि इति भवति णिचि परतः तदनन्तरं मितां ह्रस्वः इत्यनेन ह्रस्वत्वं भवति रहयति इति आयाति। लटि परस्मैपदपक्षे रहयति रहयतः रहयन्ति रहयसि रहयथः रहयथ रहयामि रहयावः रहयामः। ततः आत्मनेपदपक्षे रहयते रहयेते रहयन्ते रहयसे रहयेथे रहयध्वे रहये रहयावहे रहयामहे। लिटि परस्मैपदपक्षे रहयाञ्चकार रहयाञ्चक्रतुः रहयाञ्चक्रुः रहयाञ्चकर्थ रहयाञ्चक्रतुः रहयाञ्चक्र रहयाञ्चकार रहयाञ्चकर रहयाञ्चक्रुव रहयाञ्चक्रुम। ततः भुवः अनुप्रयोगे रहयां बभूव रहयां बभूवतुः रहयां बभूवुः रहयां बभूविथ रहयां बभूवथुः रहयां बभूव रहयां बभूव रहयां बभूविव रहयां बभूविम। ततः आत्मनेपदपक्षे
नैव असः अनुप्रयोगे रहयामास रहयामासतुः रहयामासुः रहयामासिथ रहयामासथुः रहयामास रहयामास रहयामासिव रहयामासिम। अधुना आत्मनेपदपक्षे वदामः। रहयाञ्चक्रे रहयाञ्चक्राते रहयाञ्चक्रिरे रहयाञ्चकृषे रहयाञ्चक्राथे रहयाञ्चकृड्भे रहयाञ्चक्रे रहयाञ्चक्रुवहे रहयाञ्चक्रुमहे। ततः लुटि परस्मैपदपक्षे रहयिता रहयितारौ रहयितारः रहयितासि रहयितास्थः रहयितास्था रहयितास्मि रहयितास्वः रहयितास्मः। आत्मनेपदपक्षे रहयिता रहयितारौ रहयितारः रहयितासे रहयितासाथे रहयिताध्वे रहयिताहे रहयितास्वहे रहयितास्महे। लृटि परस्मैपदपक्षे रहयिष्यति रहयिष्यतः रहयिष्यन्ति रहयिष्यसि रहयिष्यथः रहयिष्यथ रहयिष्यामि रहयिष्यावः रहयिष्यामः। आत्मनेपदपक्षे रहयिष्यते रहयिष्येते रहयिष्यन्ते रहयिष्यसे रहयिष्येथे रहयिष्यध्वे रहयिष्ये रहयिष्यावहे रहयिष्यामहे। लोटि परस्मैपदपक्षे रहयतु रहयतात् रहयतां रहयन्तु रहय रहयतात् रहयतं रहयत रहयाणि रहयाव रहयाम। आत्मनेपदपक्षे रहयतां रहयेतां रहयन्तां रहयस्व रहयेथां रहयध्वं रहयै रहयावहै रहयामहै। लङि परस्मैपदपक्षे अरहयत् अरहयताम् अरहयन् अरहयः अरहयतम् अरहयत अरहयन् अरहयाव अरहयाम। आत्मनेपदपक्षे अरहयत अरहयेताम् अरहयन्त अरहयथाः अरहयेथाम् अरहयध्वम् अरहये अरहयावहि अरहयामहि। लिङि विलिङि परस्मैपदपक्षे रहयेत् रहयेयातां रहयेत् रहयेतां रहयेयुः रहयेः रहयेतं रहयेत रहयेयं रहयेव रहयेम। आत्मनेपदपक्षे रहयेत रहयेयातां रहयेरन् रहयेथाः रहयेयाथां रहयेध्वं रहयेय रहयेवहि रहयेमहि। आशीलिङि परस्मैपदपक्षे रह्यात् रह्यास्तां रह्यासुः रह्याः रह्यास्तं रह्यास्ता रह्यासं रह्यास्व रह्यास्म। आत्मनेपदपक्षे रहयिषीष्ट रहयिषीयास्तां रहयिषीरन् रहयिषीष्ठाः रहयिषीयास्थां रहयिषीढ्वं रहयिषीय रहयिषीवहि रहयिषीमहि। ततः नुयि परस्मैपदपक्षे अरीरहत् अरीरहताम् अरीरहन् अरीरहः अरीरहतम् अरीरहत अरीरहम् अरीरहाव अरीरहाम। आत्मनेपदपक्षे अरीरहत अरीरहेताम् अरीरहन्त अरीरहथाः अरीरहेथाम् अरीरहध्वम् अरीरहे अरीरहावहि अरीरहामहि। इति लुङ्। लृङि परस्मैपदपक्षे अरहयिष्यत् अरहयिष्यताम् अरहयिष्यन् अरहयिष्यः अरहयिष्यतम् अरहयिष्यत अरहयिष्यम् अरहयिष्याव अरहयिष्याम। आत्मनेपदपक्षे अरहयिष्यत अरहयिष्येताम् अरहयिष्यन्त अरहयिष्यथाः अरहयिष्येथाम् अरहयिष्यध्वम् अरहयिष्ये अरहयिष्यावहि अरहयिष्यामहि। इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते बलप्राणने इति। तस्य बलयति इति एकं रूपं प्रदत्तं वर्तते। आम्, तत्र व्याख्याता कथयति च इत्यनुवृत्य मित्वस्य अनुकर्षणात् ह्रस्वत्वं मत्वा आह बलयतीति। अस्तु। बलयति बलयतः बलयन्ति बलयसि बलयत्थः बलयथ बलयामि बलयावः बलयामः। आत्मनेपदपक्षे बलयते बलयेते बलयन्ते बलयसे बलयेथे बलयध्वे बलये बलयावहे बलयामहे। लिटि परस्मैपदपक्षे बलयाञ्चकार बलयाञ्चक्रतुः बलयाञ्चक्रुः बलयाञ्चकर्थ बलयाञ्चक्रथुः बलयाञ्चक्र बलयाञ्चकार बलयाञ्चकर बलयाञ्चक्रुव बलयाञ्चक्रुम। भुवः अनुप्रयोगे
बलयां बभूव बलयां बभूवतुः बलयां बभूवुः बलयां बभूविथ बलयां बभूवत्थुः बलयां बभूव बलयां बभूव बलयां बभूविव बलयां बभूविम असः अनुप्रयोगे बलयामास बलयामासतुः बलयामासुः बलयामासिथ बलयामासथुः बलयामास बलयामास बलयामासिव बलयामासिम लुटिपरस्मैपदपक्षे बलयिता बलयितारौ बलयितारः बलयितासि बलयितास्थः बलयितास्थः बलयितास्मि बलयितास्वः बलयितास्म ओ न मया लिटि आत्मनेपदपक्षेन उक्तानि तानि अपि वदामि बलयाञ्चक्रे बलयाञ्चक्राते बलयाञ्चक्रिरे बलयाञ्चकृषे बलयाञ्चक्राथे बलयाञ्चकृड्भे बलयाञ्चक्रे बलयाञ्चक्रिवहे बलयाञ्चक्रिमहे अधुना लुट् परस्मैपदे बलयिता बलयितारौ बलयितारः बलयितासि बलयितास्थः बलयितास्थः बलयितास्मि बलयितास्वः बलयितास्मः आत्मनेपदपक्षे बलयिता बलयितारौ बलयितारः बलयितासे बलयितासाथे बलयिताध्वे बलयिताहे बलयितास्वहे बलयितास्महे लृटिपरस्मैपदपक्षे बलयिष्यति बलयिष्यतः बलयिष्यन्ति बलयिष्यसि बलयिष्यत्थः बलयिष्यथ बलयिष्यामि बलयिष्यावः बलयिष्यामः आत्मनेपदपक्षे बलयिष्यते बलयिष्येते बलयिष्यन्ते बलयिष्यसे बलयिष्येथे बलयिष्यद्वे बलयिष्ये बलयिष्यावहे बलयिष्यामहे लोटिपरस्मैपदपक्षे बलयतु बलयतात् बलयतां बलयन्तु बलय बलयतात् बलयतं बलयत बलयानि बलयाव बलयाम आत्मनेपदपक्षे बलयतां बलयेतां बलयन्तां बलयस्व बलयेथां बलयध्वं बलयै बलयावहै बलयामहै लङिपरस्मैपदपक्षे अबलयत् अबलयताम् अबलयन् अबलयः अबलयतम् अबलयत अबलयम् अबलयाव अबलयाम आत्मनेपदपक्षे अबलयता अबलयेताम् अबलयन्त अबलयथाः अबलयेथाम् अबलयध्वम् अबलये अबलयावहि अबलयामहि विधिलिङिपरस्मैपदपक्षे बलयेत् बलयेतां बलयेयुः बलयेः बलयेतं बलयेत बलयेयं बलयेव बलयेम आत्मनेपदपक्षे बलयेत बलयेयातां बलयेरन् बलयेथाः बलयेयाथां बलयेध्वं बलयेय बलयेवहि बलयेमहि आशीर्लिङ्गिपरस्मैपदपक्षे बल्यात् बल्यास्तां बल्यासुः बल्याः बल्यास्तं बल्यास्त बल्यासं बल्यास्व बल्यास्म आत्मनेपदपक्षे बलयिषीष्ट बलयिषीयास्तां बलयिषीरन् बलयिषीष्ठाः बलयिषीयास्थां बलयिषीढ्वं बलयिषीय बलयिषीवहि बलयिष्यीमहि ततः लुङिपरस्मैपदपक्षे अबीबलत् अबीबलताम् अबीबलन् अबीबलः अबीबलतम् अबीबलत अबीबलम् अबीबलाव अबीबलाम आत्मनेपदपक्षे अबीबलत अबीबलेताम् अबीबलन्त अबीबलथाः अबीबलेथाम् अबीबलध्वम् अबीबले अबीबलावहि अबीबलामहि लृङिपरस्मैपदपक्षे अबलयिष्यत् अबलयिष्यताम् अबलयिष्यन् अबलयिष्यः अबलयिष्यतम् अबलयिष्यत अबलयिष्यम् अबलयिष्याव अबलयिष्याम आत्मनेपदपक्षे अबलयिष्यत अबलयिष्येताम् अबलयिष्यन्त अबलयिष्यथाः अबलयिष्येथाम् अबलयिष्यध्वम् अबलयिष्ये अबलयिष्यावहि अबलयिष्यामहि ततः अग्रे धातुः भवति चियच्चयने अत्र कश्चन विशेषः उच्यमानः वर्तते सः विशेषः सूत्रेण एकेन उच्यमानः अस्ति चिस्फुरोर्णौ इत्यस्ति चिस्फुरोः इति प्रथमं पदं षष्ठ्यन्तमिदं भवति षष्ठीविभक्तेः द्विवचनान्तं णौ इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति अत्र चिश्च स्फुर्च चिस्फुरौ इतरेतरयोगद्वन्द्वः भवति तयोः चिस्फुरोः इति षष्ठमिदं सूत्रं भवति आत्वप्रकरणस्थं व्याख्याता कथयति आदे च उपदेशेषति इत्यतः आदिति विभाषा दीयतेः इत्यतः विभाषयति च अनुवर्तते इति मत्वा शेषं पूरयति आत्वं वा स्यादिति सूत्रार्थः द्रष्टव्यः
नाम शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। चिस्फुरोः नाम चि अपि च स्फुर् इत्यनयोः द्वयोः धातोः णिचि परतः आत्वं नाम आत्वं विकल्पेन स्यात् इति। सम्यक्। व्याख्याता अग्रे कथयति चिञो णिचि नाम चिञ धातोः णिचि परतः आत्वे चा इ इति स्थिते पुनः अत्र कश्चन विशेषः उच्यते। सः अस्ति अग्रे विशेषः। सूत्रं व्याख्याता इङ्गितं करोति अर्ति ह्री मूले पश्यामश्चेत् अर्ति ह्री व्ली ऋ क्नु ईक्ष्मा यातां पुङ्णौ इत्यस्ति। प्रकृते अर्ति ह्री व्ली ऋ क्नु ईक्ष्मा याताम् इति षष्ठीविभक्तेः बहुवचनान्तं वर्तते। पुक् इति प्रथमान्तं णौ इति सप्तम्यन्तं पदं भवति। प्रथमस्य पदस्य विग्रहं पश्यामः। अर्तिश्च ह्रीश्च ग्लीश्च रीश्च क्नूयीश्च क्ष्मायीश्च आच्च अर्ति ह्री ली री क्नूयी क्ष्मायातः तेषाम् अर्ति ह्री ली री क्नूयी क्ष्मायाताम् इतरेतरयोगद्वन्द्वः भवति। अपि च षष्ठीविभक्ते बहुवचनान्तमिदं पदं भवति इति तु उक्तमेव। सम्यक्। अङ्गाधिकारस्थम् इदं सूत्रं भवति। व्याख्याता कथयति अर्ति ह्री व्ली री क्नुयि क्ष्मायि आत् येषां द्वन्द्वात् षष्ठी पुक्णौ इति छेदः तदाह येषां पुक्स्यार्णौ इति। सम्यक् कथयति पुकिककार इत् उकारः उच्चारणार्थः कित्वात् अन्तावयवः एवं खलु। चाप् इ इति स्थिते च इत्यनुवर्त्य मित्वस्य अनुकर्षणेन मित्वात् ह्रस्वे च्यपि इत्यस्मात् तिबादौ परिनिष्ठितमाः च्यपयति इति। यतोहि चिञ इत्यत्रापि मित्वप्रसङ्गः अस्ति खलु, अतः। सम्यक्। ततः चपयति चययति। चययति इति आत्वाभावपक्षे अस्ति। अतः कथयति व्याख्याता आत्वाभावपक्षेत्वाः चययतीति कथयति। चेः णिचि वृद्धौ आयादेशे किं जायते चायि इति जायते। मित्वात् उबधः ह्रस्वः इति भावः चयि इति जायते। एवं खलु इति भावः। अतः प्रकृते एवं कश्चन विशेषः भवति। अतः अस्य वयं सर्वाणि रूपाणि वदामः सकृत्। तदनन्तरम् अग्रे कश्चन विशेषः अत्र उच्यमानः वर्तते। नाम णिजभावपक्षे अपि अत्र रूपाणि वर्तन्ते, परन्तु तद्विषये पूर्वोपक्षोपस्थापनपूर्वकम् अर्थात् तत्र व्याख्यागताम् अवतरणिकाञ्च पठन्तः वयम् अग्रे पठिष्यामः। आदौ अत्र आत्वपक्षीयाणि रूपाणि आत्वाभावपक्षीयाणि रूपाणि च वदामः। अपि च प्रकृते वस्तुतः आत्वपक्षे पुगागमः भवति, तदभावपक्षे तु पुगागमः न भवति खलु इत्यपि स्मर्तव्यम्। अस्तु, तर्हि चपि इत्येतस्य रूपाणि आदौ उच्यन्ते। तत्र लिटिपरस्मैपदपक्षे लटिपरस्मैपदपक्षे चपयति चपयतः चपयन्ति चपयसि चपयथः चपयथ चपयामि चपयावः चपयामः। आत्मनेपदपक्षे चपयते चपयेते चपयन्ते चपयसे चपयेथे चपयध्वे चपये चपयावहे चपयामहे। लिटि परस्मैपदपक्षे चपयाञ्चकार चपयाञ्चक्रतुः चपयाञ्चक्रुः चपयाञ्चकर्थ चपयाञ्चक्रतुः चपयाञ्चक्र चपयाञ्चकार चपयाञ्चकर चपयाञ्चकृप चपयाञ्चकृम। भुवः अनुप्रयोगे चपयां बभूव चपयां बभूवत्तुः चपयां बभूवुः चपयां बभूविथ चपयां बभूवत्थुः चपयां बभूव
चपयां बभूव चपयां बभूविथ चपयां बभूविव चपयां बभूविम असः अनुप्रयोगे चपयामास चपयामासतुः चपयामासुः चपयामासिथ चपयामासथुः चपयामास चपयामास चपयामासिव चपयामासिम लृटि आत्मनेपदपक्षे चपयाञ्चक्रे चपयाञ्चक्राते चपयाञ्चक्रिरे चपयाञ्चकृषे चपयाञ्चक्राथे चपयाञ्चकृढ्वे चपयाञ्चक्रे चपयाञ्चकृवहे चपयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे चपयिता चपयितारौ चपयितारः चपयितासि चपयितास्थः चपयितास्था चपयितास्मि चपयितास्वः चपयितास्मः। लृटि परस्मैपदपक्षे चपयिता क्षन्तव्यः लुटि आत्मनेपदपक्षे चपयिता चपयितारौ चपयितारः चपयितासे चपयितासाथे चपयिताध्वये चपयिताहे चपयितास्वहे चपयितास्महे। लृटि परस्मैपदपक्षे चपयिष्यति चपयिष्यतः चपयिष्यन्ति चपयिष्यसि चपयिष्यथः चपयिष्यथा चपयिष्यामि चपयिष्यावः चपयिष्यामः। आत्मनेपदपक्षे चपयिष्यते चपयिष्येते चपयिष्यन्ते चपयिष्यसे चपयिष्येथे चपयिष्यध्वे चपयिष्ये चपयिष्यावहे चपयिष्यामहे। लोटि परस्मैपदपक्षे चपयतु चपयतात् चपयतां चपयन्तु चपय चपयतात् चपयतं चपयत चपयानि चपयाव चपयाम। आत्मनेपदपक्षे चपयतां चपयेतां चपयन्तां चपयस्व चपयेथां चपयध्वं चपयै चपयावहै चपयामहै। लङि परस्मैपदपक्षे अचपयत् अचपयताम् अचपयन् अचपयः अचपयतम् अचपयत अचपयम् अचपयाव अचपयाम। आत्मनेपदपक्षे अचपयत अचपयेताम् अचपयन्त अचपयथाः अचपयेथाम् अचपयध्वम् अचपये अचपयावहि अचपयामहि। विधिलिङ्गि परस्मैपदपक्षे चपयेत् चपयेतां चपयेयुः चपयेः चपयेतं चपयेत चपयेयं चपयेव चपयेम। आत्मनेपदपक्षे चपयेत चपयेयातां चपयेरन् चपयेथाः चपयेयाथां चपयेध्वं चपयेय चपयेवहि चपयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे चप्यात् चप्यास्तां चप्यासुः चप्याः चप्यास्तं चप्यास्ता चप्यासं चप्यास्व चप्यास्म। आत्मनेपदपक्षे चपयिषीष्ट चपयिषीयास्तां चपयिषीरन् चपयिषीष्ठाः चपयिषीयास्थां चपयिषीढ्वं चपयिषीय चपयिषीवहि चपयिषीमहि। ततः लुङि परस्मैपदपक्षे अचीचपत् अचीचपताम् अचीचपन् अचीचपः अचीचपतम् अचीचपत अचीचपम् अचीचपाव अचीचपाम। आत्मनेपदपक्षे अचीचपत अचीचपेताम् अचीचपन्त अचीचपथाः अचीचपेथाम् अचीचपध्वम् अचीचपे अचीचपावहि अचीचपामहि। लृङ्लकारे परस्मैपदपक्षे अचपयिष्यत् अचपयिष्यताम् अचपयिष्यन् अचपयिष्यः अचपयिष्यतम् अचपयिष्यत अचपयिष्यन् अचपयिष्याव अचपयिष्याम इति आत्वपक्षे पुकिसति रूपाणि। आत्वाभावपक्षे रूपाणि भवन्ति। तत्र लटि परस्मैपदपक्षे चययति चययतः चययन्ति चययसि चययथः चययथ चययामि चययावः चययामः। आत्मनेपदपक्षे चययते चयययेते चययन्ते चययसे चययेथे चययध्वे चयये चययावहे चययामहे। लिटि परस्मैपदपक्षे चययाञ्चकार चययाञ्चक्रतुः चययाञ्चक्रुः चययाञ्चकर्थ चययाञ्चक्रतुः चययाञ्चक्र चययाञ्चकार चययाञ्चकर चययाञ्चकृव चययाञ्चकृम। भुवः अनुप्रयोगे चययां बभूव चययां बभूवतुः चययां बभूवुः चययां बभूविथ चययां बभूवथुः चययां बभूव चययां बभूव चययां बभूविव चययां बभूविम। असः अनुप्रयोगे चययामास चययामासतुः चययामासुः चययामासिथ चययामासथुः चययामास चययामास चययामासिव चययामासिम। ततः लुटि परस्मैपदपक्षे चययिता चययितारौ चययितारः चययितासि चययितास्थः चययितास्था
चययितास्मि, चययिता स्वः, चययिता स्मः। ततः आत्मनेपदपक्षे चययिता, चययितारौ, चययितारः, चययितासि, नैव चययितासे, चययितासाथे, चययिताध्वे, चययिताहे, चययिता स्वहे, चययिता स्महे। मया आम् अस्तु सम्यक्। आत्मनेपदपक्षे नैव लृटिपरस्मैपदपक्षे चययिष्यति, चययिष्यतः, चययिष्यन्ति, चययिष्यसि, चययिष्यथः, चययिष्यथ, चययिष्यामि, चययिष्यावः, चययिष्यामः। आत्मनेपदपक्षे चययिष्यते, चययिष्येते, चययिष्यन्ते, चययिष्यसे, चययिष्येथे, चययिष्यध्वे, चययिष्ये, चययिष्यावहे, चययिष्यामहे। तथा लोटिपरस्मैपदपक्षे चययतु, चययतात्, चययतां, चययन्तु, चययत, चयय, चययतात्, चययतं, चययत, चययानि, चययाव, चययाम। आत्मनेपदपक्षे चययतां, चययेतां, चययन्तां, चययस्व, चययेथां, चययध्वं, चययै, चययावहै, चययामहि। ततः लुङिपरस्मैपदपक्षे नैव लङिपरस्मैपदपक्षे अचययत्, अचययताम्, अचययन्, अचययथाः, अचययथाम्, अचययध्वम्, अचयये, नैव पुनः वदामि, अचययत्, अचययताम्, अचययन्, अचययथाः, नैव अचययः, अचययतम्, अचययत, अचययम्, अचययाव, अचययाम। आत्मनेपदपक्षे अचययत, अचययेताम्, अचययन्त, अचययथाः, अचययेथाम्, अचययध्वम्, अचयये, अचययावहि, अचययामहि। विधिलिङ्गिपरस्मैपदपक्षे चययेत्, चययेयातां, नैव चययेत्, चययेतां, चययेयुः, चययेः, चययेतं, चययेत, चययेयं, चययेव, चययेम। आत्मनेपदपक्षे चययेत, चययेयातां, चययेरन्, चययेथाः, चययेयाथां, चययेध्वं, चययेय, चययेवहि, चययेमहि। आशीलिङ्गिपरस्मैपदपक्षे चय्यात्, चय्यास्तां, चय्यासुः, चय्याः, चय्यास्तं, चय्यास्थ, चय्यासं, चय्यास्व, चय्यास्म। ततः आत्मनेपदपक्षे चययिषीष्ठ, चययिषीयास्तां, चययिषीरन्, चययिषीष्ठाः, चययिषीयास्थां, चययिषीढ्वं, चययिषीय, चययिषीवहि, चययिषीमहि। ततः लुङः परस्मैपदपक्षे अचीचयत्, अचीचयताम्, अचीचयन्, अचीचयः, अचीचयतम्, अचीचयत, अचीचयम्, अचीचयाव, अचीचयाम। आत्मनेपदपक्षे अचीचयत, अचीचयेताम्, अचीचयन्त, अचीचयथाः, अचीचयेथाम्, अचीचयध्वम्, अचीचये, अचीचयावहि, अचीचयामहि। ततः आशीलिङ्गिपरस्मैपदपक्षे अचययिष्यत्, अचययिष्यताम्, अचययिष्यन्, अचययिष्यत्, अचययिष्यः, अचययिष्यतम्, अचययिष्यत, अचययिष्यम्, अचययिष्याव, अचययिष्याम। ततः आत्मनेपदपक्षे अचययिष्यत, अचययिष्येताम्, अचययिष्यन्त, अचययिष्यथाः, अचययिष्येथाम्, अचययिष्यध्वम्, अचययिष्ये, अचययिष्यावहि, अचययिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे उच्यते व्याख्यात्रा ननु चियधातोः इह ङित्करणं व्यर्थम् ण्यन्तात् णिचश्च इत्येव उभयपदसिद्धेः चौरादिकस्य नित्यं ण्यन्तत्वेन चयति चयते इति केवलस्य ण्यन्तस्य शशसिङ्गायमाणत्वात् इत्यत आह ङित्करणसामर्थ्यात् नाम पूर्वं यथा इदित्करणसामर्थ्यात् कार्यं साध्यते नाम निजभावपक्षः अपि साध्यते तद्वत् स एव विचारः अत्र निमित्तं भिन्नं तावदेव पूर्वम् इदित्करणं पुरस्कृत्य अयं विचारः कृतः अत्र ङित्करणं पुरस्कृत्य अयं विचारः क्रियमाणः अस्ति एवं खलु ङित्करणसामर्थ्यात् मूलोक्तं खलु ङित्करणसामर्थ्यादस्य णिजविकल्पः चयते
प्रणिचयति प्रनिचयति कथयति। एवञ्च निजभावपक्षे उभयपदार्थमिह ञित्करणम् अर्थवदिति भावः। एवं खलु। अतः प्रकृते ञित् सामर्थ्यं स्वरितञ्ञितः कृतभिप्रायक्रियाफलेन निजभावपक्षे अपि उभयपदित्वं लप्स्यते इति भावः। अतः लटि परस्मैपदपक्षे निजभावे चयति चयतः चयन्ति चयसि चयतः चयतः चयामि चयावः चयामः आत्मनेपदपक्षे चयते चयेते चयन्ते चयसे चयेथे चयध्वे चये चयावहे चयामहे। लिटि परस्मैपदपक्षे चिचाय चिचियतुः चिचियुः चिचा चिचयिथ चिचियथुः चिचा चिचय चिचाय चिचय चिचयिव चिचयिम खलु। आत्मनेपदपक्षे चिच्चे चिच्चाते चिच्चिरे चिच्चिषे चिच्चाथे चिच्चिध्वे चिच्चे चिच्चिवहे चिच्चिमहे। लुटि परस्मैपदपक्षे चेता चेतारौ चेतारः चेतासि चेतास्थः चेतास्था चेतास्मि चेतास्वः चेतास्मः। आत्मनेपदपक्षे आम् तत्र चेता चेतारौ चेतारः चेतासे चेतासाथे चेताध्वे चेताहे चेतास्वहे चेतास्महे। लृटि परस्मैपदपक्षे चेष्यति चेष्यतः चेष्यन्ति चेष्यसि चेष्यत्थः चेष्यथः चेष्यामि चेष्यावः चेष्यामः। आत्मनेपदपक्षे चेष्यते चेष्येते चेष्यन्ते चेष्यसे चेष्येथे चेष्यध्वे चेष्ये चेष्यावहे चेष्यामहे। एवं खलु। लोटि परस्मैपदपक्षे चयतु चयतात् चयतां चयन्तु चय चयतात् चयतं चयत चयानि चयाव चयाम। आत्मनेपदपक्षे चयतां चयेतां चयतां चयेतां चयन्तां चयस्व चयेथां चयध्वं चयै चयावहै चयामहै। लङि परस्मैपदपक्षे अचयत् अचयताम् अचयन् अचयः अचयतम् अचयत अचयम् अचयाव अचयाम। आत्मनेपदपक्षे अचयत अचयेताम् अचयन्त अचयथाः अचयेथाम् अचयध्वम् अचये अचयावहि अचयामहि। विधिलिङ्गपक्षे चयेत् चयेतां चयेयुः चयेः चयेतं चयेत चयेयं चयेव चयेम। आत्मनेपदपक्षे चयेत चयेयातां चयेरन् चयेथाः चयेयाथां चयेध्वं चयेय चयेवहि चयेमहि। आशीलिङ्गि परस्मैपदपक्षे छियात् छियास्तां छियासु अकृतसार्वधातुकयोर्दीर्घः इत्यनेन दीर्घः अत्र स्मर्तव्यः। छियास्तां छियास्ता कथं पुनः वदामि। छियात् छियास्तां छियासुः छियाः छियास्तं छियास्ता छियासं छियास्व छियास्म। आत्मनेपदपक्षे चेशीष्ट चेशियास्तां चेशीरन् चेशीष्ठाः चेशियास्थां चेषिध्वं चेषीय चेषीवहि चेषीमहि। ततः लुङि परस्मैपदपक्षे अचैषीत् अचैष्टाम् अचैषुः अचैषीः अचैष्टम् अचैष्ट अचैषम् अचैष्व अचैष्म। आत्मनेपदपक्षे अचेष्ट अचेष्ट अचेषताम् अचेषत अचेष्टाः अचेषताम् अचेष्वम् अचेषे अचेषे अचेष्वहि अचेष्महि। लृङि परस्मैपदपक्षे अचेष्यत् अचेष्यताम् अचेष्यन् अचेष्यः अचेष्यतम् अचेष्यत अचेष्यम् अचेष्याव अचेष्याम। आत्मनेपदपक्षे अचेष्यत अचेष्येताम् अचेष्यन्त अचेष्यथाः अचेष्येथाम् अचेष्यध्वम् अचेष्ये अचेष्यावहि अचेष्यामहि इति अत्र रूपाणि इमानि भवन्ति। अग्रे कथयति शेषे विभाषा कखादावशान्त उपदेशे इति णत्वविकल्पं मत्वा आह प्रणिचयति प्रनिचयति मूले उक्तं खलु। अग्रे कथयति नान्ये मितो अहेतौ इति चुरादिगणसूत्रं। चुरादिगणे इदं सूत्रं पठ्यते। प्रयोजनान्तरकारणात् पूर्वमिदं सूत्रम् अस्माभिः श्रुतं। प्रकरणे तु अधुना पठ्यमानं वर्तते। कोऽर्थः व्याख्यातः कथयति आदौ पदच्छेदं कथयति अहेतौ इति पदच्छेदः अहेतौ इति छेदः नान्ये मितः अहेतौ कथयति हेतुमति च इत्यनेन सूत्रेण विहितः णिच् हेतुशब्देन विवक्षितः। सः न भवति इति अहेतुः स्वार्थणिच्
तस्मिन् परे इति लभ्यते। किमपेक्षया अन्ये इत्याकाङ्क्षायाम् इतः प्राग् पठितज्ञपादिच्यन्तेभ्य इति लभ्यते। तदाह अहेतौ स्वार्थे णिचित्यादिना मूल्योक्तं खलु। अहेतौ स्वार्थे णिच् ज्ञपादिभ्यः अन्ये मितः न स्युः। तेन शमादीनाम् अमन्तत्वप्रयुक्तं मित्वन्न एवं खलु। कथयति अहेतौ इत्यस्य व्याख्यानं स्वार्थे णिचीति। तेनेति ज्ञपादित्यन्तव्यतिरिक्तचुरादीनां मित्वनिषेधेन इत्यर्थः। वानव शमादीनाम् अमन्तत्वप्रयुक्तं मित्वन्न तर्हि शम आलोचने अमरोगे इत्यादीनाम् अग्रे चुरादौ पठिष्यमाणानाम् इत्यर्थः। अमन्तत्वेति जनी तदेव गणसूत्रं पूर्वं पठितं खलु। जनीजृषक्नसुरञ्जोमन्ताश्च इत्यमन्तत्वनिमित्तकमित्यर्थः इति स्पष्टं खलु। नान्ये मितः अहेतौ अस्य यद्यपि अयं पूर्वमपि इदं गणसूत्रं पूर्वमपि अस्माभिः पठितम् अस्ति, अत्र तु उच्यमानम् अस्ति। कोऽर्थः अहेतौ अर्थात् स्वार्थिके णिचि परतः सति ज्ञपादिपञ्चधातुभ्यः भिन्नाः ये सन्ति ते मितः न भवन्ति एवं खलु इति भावः। अतः अयं सिद्धान्तः अग्रे प्रयोजनाय भविष्यति। अत्र सद्यः तावत् प्रयोजनं नास्ति चेदपि अग्रे तु अस्य प्रयोजनम् अस्माभिः स्मर्तव्यं भविष्यत्येव। एवं खलु। आम् ततः अग्रे किमुच्यते इति द्रष्टव्यम्। आम् अग्रे व्याख्याता तु अग्रिमधातुविषये चर्चां कुर्वन्नस्ति। तत्र अस्माभिः अग्रिमः धातुः अधुना गृहीतुं शक्यः। घट्टचलने इत्यस्ति। चलनार्थकः एषः धातुः अस्ति। गतधातोस्तु सर्वाणि रूपाणि अस्माभिः उक्तानि सन्ति। सैद्धान्तिकाश्च विशेषाः तत्र दृष्टाः वर्तन्ते एव। घट्ट इति धातोः णिचि सति घट्टि इति धातुः भवति। अण्यन्तः धातुः घट्टि इति भवति। आम् तस्य लटि परस्मैपदपक्षे घट्टयति घट्टयतः घट्टयन्ति घट्टयसि घट्टयथः घट्टयथ घट्टयामि घट्टयावः घट्टयामः। आत्मनेपदपक्षे घट्टयते घट्टयेते घट्टयन्ते घट्टयसे घट्टयेथे घट्टयद्धे घट्टये घट्टयावहे घट्टयामहे। लृटि परस्मैपदपक्षे घट्टयाञ्चकार घट्टयाञ्चक्रतुः घट्टयाञ्चक्रुः घट्टयाञ्चक्रथ घट्टयाञ्चक्रतुः घट्टयाञ्चक्र घट्टयाञ्चकर घट्टयाञ्चकार घट्टयाञ्चक्र घट्टयाञ्चकृभ घट्टयाञ्चकृम भुवः अनुप्रयोगे घट्टयां बभूव घट्टयां बभूवतुः घट्टयां बभूवुः घट्टयां बभूविथ घट्टयां बभूवथुः घट्टयां बभूव घट्टयां बभूव घट्टयां बभूविव घट्टयां बभूविम असः अनुप्रयोगे घट्टयामास घट्टयामासतुः घट्टयामासुः घट्टयामासिथ घट्टयामासथुः घट्टयामास घट्टयामास घट्टयामासिव घट्टयामासिम। आत्मनेपदपक्षे घट्टयाञ्चकार घट्टयाञ्चक्रे घट्टयाञ्चक्राते घट्टयाञ्चक्रिरे घट्टयाञ्चकृषे घट्टयाञ्चक्राथे घट्टयाञ्चकृड्ढे घट्टयाञ्चक्रे घट्टयाञ्चकृवहे घट्टयाञ्चकृमहे। लुटि परस्मैपदपक्षे घट्टयिता घट्टयितारौ घट्टयितारः घट्टयितासि घट्टयितास्थः घट्टयितास्थः घट्टयितास्मि घट्टयितास्वः घट्टयितास्मः। आत्मनेपदपक्षे घट्टयिता घट्टयितारौ घट्टयितारः घट्टयितासे घट्टयितासाथे घट्टयिताद्वहे घट्टयिताहे घट्टयितास्वहे घट्टयितास्महे इति लुटि च रूपाणि भवन्ति। अस्य धातोः लृट आरभ्य रूपाणि वयमग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंहर्यते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधकथ्यन्ते तृतीयाध्यायगोचराः एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 14 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।